मुनित्रय प्रार्थना येनाक्षर समामनायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः येन धौता गिरःपुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम् ॐ नमः पाणिनि कात्यायन पतञ्जलिभ्यः शब्दविद्या संप्रदाय प्रवर्तकेभ्यो मुनिभ्यो महद्भ्यो गुरुभ्यः. इन द लास्ट क्लास वी हैव टेकन अप द लास्ट सूत्रम 3141. Thereafter, 42nd sutram is only about Vedic grammar. So, we are not taking it up. Now, we will take up the 43rd rule. 3143. Chili Lungi iti sutram. Chili Lungi dhatoho iti anuvartate. धातोहो लुंगि परतः चिलि प्रत्ययो भवति इत्यर्थः. इन द लास्ट क्लासेस आई ट्राइड टू एक्सप्लेन द 10 लकारास इन व्हिच द धातुस प्रिवेल एंड लुंगि इज वन सच लकार. लुंग प्रत्यय विधान सूत्रम अष्टाध्याय्यां भूते लुंग इति सूत्रेण भूतकालार्धे लिंग लकार प्रयोगो भवति इत्यर्थः. तदा अनन्तरं अनद्यतने लंग इति अनद्यतने भूते लंग इति प्रत्ययः इत्युक्तम्. तस्माद् अनन्तरं परोक्षे लिट्टि इत्यपि उक्तम्. नाम परोक्षे अनद्यतने भूतकाले लिट् प्रत्ययो भवति. अबाउट लिट् वी हैव टेकन अप सम सूत्रास विथ आम प्रत्ययः जस्ट रिसेंटली ओनली इन द लास्ट क्लास. नाउ बिकॉज फॉर अनद्यतन भूतकालः एंड परोक्ष भूतकालः लंग एंड लिंग लिट् आर रेस्पेक्टिवली prescribed. That is why bhute lung iti lung lakara, the present lung lakara which we are dealing today, this is regarding this samanya bhutakalaha. Bhutakala in general. That means when anadyatana iti ardho nasti, when we are dealing with bhutakala, past tense, when a particular word stating that has happened in the past, yesterday or day before, then lung is to be used. And if it has happened yesterday or before, also it has happened in the absence of the vakta, the speaker, then lit is to be used. So the remaining bhutakala lakara is lung. So lung should be used in bhutakala, past tense, when this anadyatana and paroksha meanings are not there. So that is why we say it is samanya bhutakalaha. Samanya bhutakalaha means it happened. It will tell it has happened. It does not specify when. So, atra chili iti pracheye, bhutakalarthe chili pracheyo bhavati. Chili iti pracheye, that it contains chakara, lakara and ikara. Chakaraha ittu bhavati, ikaraha uccharanartha bhavati. So when chakara and ikara is removed, we get only one lakara. So this is also a lakara. Because this is bhutakala lakara, la lakara persists there in that chili. Chakara has been made it for swarardham.
just to prescribe a particular swara. And this ikara is uccharanartha. We are not telling that is it, because tena itasya itaha prayojanam nasti. There is no purpose behind ikara it. Uccharanarthaha ikaraha iti ucchate. Now we are going to tell, we are not going to use this chili prachaya for lung lakara automatically. This chili is never used in the later sutras. In the place of this chili, we get some, say, 5 adeshas. Then why at all this chili is used? You could have started the adeshas to begin with. That means, chili, the particular chit swara is there. That is why we have started with this chili. The remaining prescriptions being going to be told in the later sutras, they will be in the place of chili. For example, now we are dealing with 43rd sutra. In the 44th sutra, we are going to impose in the place of chili sich prachaya. And then in sutras 45, 46 and 47, we are going to impose in the place of chili ksa iti prachaya. In the sutras from 48 to 51, 4 sutras, we are going to prescribe changa iti adeshaha in the place of chili. Next, 52 to 59, these 8 sutras, we are going to impose in the place of chili anga iti prachaya. In the remaining, from 60 to 66, that means up to sutra number 66, we are going to deal with chili adeshas. So there, in these 7 sutras, from 60 to 66, we are going to impose chin iti adesha in the place of chili. So these adeshas, again, sich means only sakara. Chakaraha, swarardhaha. Ksa means kakaraha ittu bhavati, sa sishyate. Chang iti, atra chakaraha ittu, nakaraha ittu, swarardham eva. That means here only a persists. Ang, atra api, nakaraha ittu bhavati, gunavruddhikarya. Nivurchartha a sishyate. Chin atrapi chakaraha itubhavati, nakaraha itubhavati, nakaraha it is for vrujchartha. So here also in chin we are going to get e. So these are the 5 prachayas being imposed in the place of chili in the coming sutras. Chili iti etesham sarvesham api samanya prachayaha. Now we will go to the actual Adesha Sutras of this chili. The first sutram is 44. Chilehe sichi. Dhatoho anuvartate lungi api. Dhatohi dhatoho lungi pare lung lakare yukte. Ling lung lakaraha tatra yojitas chet. Chili iti prachayah vihitaha purvam. Chilehe sthane sich adesho bhavati iti asya sutrasya arthaha. Yatha chili chakaraha ikaraha uccharnadha chakaraha it. Atrapi sich madhye api adeshasya sichaha api chakaraha swarartha. Then when the doubt arises here, you are imposing sichi in the place of chili. Already that in the chili, chakara is for swarartha. Then why this sichi again is second chakara here for the adesha? Means there when chili is imposed, adagama is going to be imposed before the dhatu. Adagamasya udatta swaraha. Lung, lung, rungchu, ad, udattaha. Iti sutra na. Whatever adagamaha. Adagamaha means akara agamaha dhatohu purvam. Akaraha udatta swarartha.
चकार हस्तु अंतोदात्तर्थः दट इज आदि उदात्तम भवति अंग अट चकार अंतोदात्तम भवति अगेन इफ यू आर गोइंग टू इंपोज सिचि एंड चकार आल्सो चकार तस्य तत्र चित्त स्वरम भवति सो दिस चित्त स्वरम चित्त स्वरः विल बी सफरिंग बिकॉज ऑफ दिस उदात्त स्वरः इन ऑर्डर टू सी दैट चित्त स्वरा इज नॉट डजंट सफर बिकॉज ऑफ द अनदर स्वरा प्रीवियसली इम्पोज्ड नाउ अगेन दिस चकारा इज मेड एज ए इत इन दिस स्विच स्विच मीन्स केवल सकार नाउ वी विल टेक अप सम धातुस कृ दुक्री करणे इत्यर्थे कृ इति धातुः तस्मात् लुंग लुंग लंग रुंचु अड उदात्तः इति सूत्रेण लुंगि लकारे लंगि लकारे रुंगि लकारे च धातोः पूर्वं अट्टिति आगमः भवति अकारः आगमत्वेन तत्र भवति दट मीन्स वी हैव टू ऐड अकार बिफोर दि धातु सो अकार इफ इट इज ऐडेड आफ्टर बिफोर क्रु आ कृ लुंग भवति लुंगि परे च्लिहि भवति च्लेहे सिच् विहितमत्र तो सिच् मीन्स सकारः आ क्रु प्लस स सिच् मीन्स स तस्मात् ति ति इति परस्मैपद तिङ् प्रत्ययः दट इज टू बी एडेड एट द एंड ति इत्यस्य इकारस्य लुंगि च लंग च लृंग च इकारस्य लोपो भवति इतश्च इति सूत्रेण सो ति बिकम्स त थ्रूआउट लुंग लकार प्रयोग दि ति बिकम्स त देन दि रूपा विल बी आ अडागमः त्रु धातुः सिचि स एंड देन त हियर सिचि वृद्धिः परस्मैपदेषु इति सूत्रेण सिचि परे धातोः वृद्धिर्भवति व्हाट इज द धातु हियर कृ ऋकारान्तः ऋकारस्य वृद्धिः ऋकारस्य वृद्धि आ रपरत्वेन आगच्छति ऋकारस्थाने यत् अण् भवति उरण् रपरः इति सूत्रेण ऋकारस्थाने यद् अण् भवति तद् रपरत्वेन आगच्छति ऋकारस्थाने इदानीम् आ आगतः आ रपरत्वेन आगच्छति आर् भवति देन् आ बिकम्स् आ प्लस् क्रु क्रु बिकम्स् कार् आ प्लस् कार् प्लस् स् प्लस् त् नौ रेफात् परस्य कार् इति रेफः वर्तते तस्मात् परस्य सकारस्य सकारादेशो भवति आदेश प्रत्यययोः इति इण्कोः इति अनुवर्तमाने आदेश प्रत्यययोः इति सूत्रेण आफ्टर रकार वट एवर सकार इन प्रत्यय इज देयर दट सकार विल गेट सकारादेशः सो हियर अकार प्लस ष प्लस त इदन दि अनदर कार्य आल्सो इज देयर दिस इज त इति अपृक्त प्रत्ययः अपृक्त एकाल प्रत्ययः इति पूर्वं उक्तं संज्ञा प्रकरणे प्रथमपादे प्रथम अध्याये अस्ति शिचो अपृक्ते इति सूत्रेण अस् इति धातोश्च शिचि परे च अपृक्ते हलि परे तकार हियर तकार इज अपृक्त हल अपृक्ते ईडागमो भवति अस्ति शिचो अपृक्ते ईडागमः तेन ईडागमः आगच्छति कुत्र आगच्छति तकारात् पूर्वम् ई तकार विल बिकम ईत् देन इफ यू ऐड दट टू दि एर्लियर प्रक्रिया अ कार श प्लस ई प्लस त यू जॉइन ऑल दोस थिंग्स अकार शीत इति रूपं भवति What do you mean by akarshit? Bhutakale, kru dhatuhu.
प्रथम पुरुष एकवचनम दट इज ही हैड डन इट इत्यर्थः कृतवान इत्यर्थः एवमेव अनदर धातु आल्सो वी कैन टेक फॉर उदाहरणत्वम अहार्षीत हृधातोः लुंग लकारे प्रथम पुरुष एकवचन प्रयोगः प्रक्रिया सेम थिंग एज बिफोर आ हृ प्लस स प्लस ति देन सिचि वृद्धि परस्मैपदेषु अहार प्लस सि प्लस ईडागमः ईत सकारस्य षकारः अहार्ष प्लस ईत अहार्षीत हृ हरणे इति धातोः लुङ्लकारे सिचि आदेशे प्रथम पुरुष एकवचनम् अहार्षीत मीन्स he has taken it away he had taken it away bhutakala now there is a vartika adding some more dhatus here wherein chini iti pratyayasya sicchi vikalpena vihitah we'll take up that vartikam spursha mrusha krisha trupa drupam सिज्युवा वक्तव्यः वा मीन्स विकल्प एतेभ्यः धातुभ्यः स्पृश मृश कृश त्रुप द्रुप इति इन द सेम ऑर्डर वी विल टेक द मीनिंग्स आल्सो स्पृश स्पर्शने टचिंग मृश आमर्शने टचिंग आल्सो इज देयर बट आल्सो टू थिंक अबाउट टू इंक्वायर अबाउट कृष विलेखने विलेखन मीन्स प्लविंग इन एग्रीकल्चरल ऑपरेशंस आर टू ड्रा कृष विलेखने त्रुप प्रीणने प्रीणनम मीन्स टू गेट सैटिस्फैक्शन टू बी प्लीज्ड टू बी सैटिस्फाइड आर टू सैटिस्फाई आर टू प्लीज समबडी द्रुप हर्ष मोहनयोः हर्ष मीन्स प्लेजर Mohana means getting enchanted, to be pleased, to be enchanted, to be proud, ichadi arthaha. Etebhyaha, panchabhyaha dhatubhyaha, lungilakare chilehe sichi vikalpena bhavati. Vikalpena bhavati chukte bhavet na bhavetcha. If sichi is a sichi occurs there, सिच कार्याणि भवन्ति स्पृश मृश कृश इति दीस थ्री धातुस वी आर गोइंग टू टेल अनदर सूत्र जस्ट आफ्टर दिस सूत्र दट इज क्ष वी आर गोइंग टू यूज केन सूत्रेण शलह इगुपधादनिटः क्षः इति सूत्रेण सो फॉर दिस थ्री धातुस इन केस सिच इज नॉट यूज्ड वी हैव टू यूज क्ष सक स त्रुप द्रुप इति एताभ्याम धातुभ्याम वी आर गोइंग टू टेल अनदर सूत्र पुषादि द्युतादि रुदितः परस्मैपदेषु इति अत्र अंग विहितः If sich is not imposed on this, alternatively, ang will be imposed. Ang means a. So, sich pachche ekam rupam bhavati. Prathama trayanam dhatunam vikalpe ksa bhavati. And then, the remaining two dhatus vikalpe ang bhavati. Now, we will take up one by one. स्पृश स्पर्शने अस्मा धातो हो इफ सिच इज नॉट एम्प्लॉयड क्सा इज टू बी एम्प्लॉयड एज बिफोर सेल दिस इज सेलंत धातु शकारांत रुकार उपधा अस्ति तस्मात् क्सा इति च्लेहे क्सा भवति इति कमिंग सूत्रम सो इफ यू एम्प्लॉय क्सा दट इज सा अडागमः अ स्पृश
सा प्लस ती इतस्य इति ति त भवति अत्र स्पृशे इति शकारांत धातुः शकारांत धातुभ्यः सकारः इति अन्येन सूत्रेण आदेशो भवति व्रश्च भ्रश्च सृज मृज यज राज भ्राज छशाम सह झलि परे अन्ते च इति सूत्रेण अत्र स्पृशधातोः सकारस्य सकारादेशो भवति सो इफ यू मेक सकार इन द प्लेस ऑफ शकार आ स्पृश सा प्रसुत हियर सम अदर कार्याणि विल बी कमिंग षडोः कः सि इति सूत्रेण सकारात् परे सकारादौ प्रत्यये परे अथवा सकारे परे सकारस्य च सकारस्य ककारादेशो भवति सो हियर आ स्पृक् प्लस सा प्लस त भवति अनन्तरं ककारात् परं सकारस्य सकारः इत पूर्वसूत्रेण दट् ईस् आदेश प्रत्यययोः इन्कोः देन् सकार गेट्स् सकार अस्पृश् अस्पृ अस्पृक् अस्पृक् प्लस ष ककार एण्ड् सकार छकार अस्पृच्छत् इति रूपं भवति अस्पृच्छत् इति स्पृशिधातोः सप्रत्यये योगे लुङि रूपम् विकल्पे सिच् भवति किल तत्र शिशं विधीय पश्यामः आ स्पृशि शिच् प्रसुत् अत्र अन्यत् कार्यमपि आगच्छति अनुदात्तस्य च ऋदुपदस्य अन्यतरस्याम् इति सूत्रेण ऋदुपदस्य धातुभ्यः अनुदात्त धातुभ्यः ऋदुपदस्य विकल्पेन अम् इति आगमो भवति व्हाट डस इट मीन दिस इज स्पृश्य धातुः ऋदुपद धातुः ऋकारः वर्तते उपधारूपेण सो हियर अमागम विल कम अमागम अम मीन्स आगम एतद् मित् आगम मिद् अचो अन्त्यात् परः इति सूत्रेण एषः आगमः यस्मात् शब्दात् विधीयते तस्मिन् शब्दे अन्त्य अकारात् अञ्च अचः परो भवति हियर् स्पृश ऋकारः अच् वर्तते तस्मात् परं भवति अ इति आगमः सो वेन् यु मेक् दिस् आगम स्पृ प्लस् आ प्लस् श भवति आ स्पृ आ श एण्ड् देन् सिच् एण्ड् सिच् एण्ड् त नौ हियर् स्पृ प्लस् आ इति स्थिते सन्धिसूत्रेण युको यणचि इति सूत्रेण स्पृ इत्यस्य ऋकारस्य रेफः भवति देन् इट् बिकम्स् अस्प्र अस्प्र श प्लस् स प्लस् त हियर् अनदर् कार्य विल् कम् दट् ईस् हियर् हलन्तम् एतद् स्पृशिधातुः हलन्तम् वद व्रज हलन्तस्य अचः सिचिवृद्धिः परस्मैपदेषु इति कार्यम् अत्र आगत्य किं भवति अत्र वृद्धिर्भवति अत्र स्प्रा इति उक्तं किल स्प्रा तस्मात् वृद्धिः स्प्रा भवति अस्प्रा प्लस् श प्लस् स प्लस् त अगेन् हियर् शकारस्य शकारः व्रश्च भ्रश्च सृज मृज यज राज छशाम् इति सूत्रेण अत्र शकारस्य शकारः पुनः षडोः कः सि इति सकारस्य ककारः ककारात् परं सकारस्य आदेशप्रत्यययोः इति सकारादेशः सो अल्टिमेट्लि इट् बिकम्स् अस्प्राक् प्लस् ष प्लस् त अत्र त इति त इति अपृक्तप्रत्ययः अस्ति शिचो अपृक्ते इति सूत्रेण ईडागमः देन् इट् बिकम्स्
Aspraak plus s plus e plus t. Aspraachit. Iti rupam bhavati. This prakriya, it contains many sutras. All these sutras we are going to get in future in Ashtadhyayi. But here, to arrive at this aspraachit rupam, even though this stands as a rule to demonstrate sa bhavati, spruchidhatoho vikalpe sa bhavati iti vaktum, this rupa has been taken. But to obtain this rupa, there are so many sutras which we are going to study later only. They are to be applied here. So after applying all those rules, aspraachit iti, atra mukhya visayaha asmin sutre, atra spruchidhatoho lungi chlehe sa adesho vikalpena bhavati icheva atra mukhya visayaha. Now here also again anudatasya cha rudupadasya anyatarasyam am iti uktam amagamaha vikalpena bhavati yad yatra amagamaha bhavati tad rupam uktameva yatra am na bhavati tatra rupam kim bhavati tadapi evameva bhavati atra amagamaha na bhavati tena kim bhavati a spurushi plus s plus t iti sthite atra rukarasyaiva vruddhir bhavati a spar plus sh plus s plus ti t aspar punaha shadoho kahasi asparak s t aspa aspar chit idagamaha aspa. All the other karyas will come here. Only the karya which does not come here is rukarasyaiva vruddhihi amagamaha na bhavati asparchit iti rupam. So we got three rupas here. Atra spruchidhatoho trini rupani ekatra uktani chet aspruchyat iti sa adesha pache asprachit atra sichi amagame krute asprachit asparchit iti amagama abhavi aspruchyat asprachit asparchit iti trini rupani bhavati spruchidhatoho sapratyaye vihite. And then mrusha iti dhatu, we will take this mrusha dhatu. Mrusha amarshane iti dhatu tasyapi sa adhava sichi bhavati sichi madhye api punaha ambhavaha am abhavaha api bhavati tena yathakramam rupani uktani chet mrushadhatoho sapratyaye yoje amrukshat iti rupam bhavati yatha purvam eva sayoge rupam sikkipakshe amagame krute amrakshi iti rupam bhavati sarvam api purvavat eva prakriya ammasya agamaha ammagamasya abhave amarchit iti rupam bhavati prakriya purvam uktam eva evam trini rupani bhavanti mrusha amarshyaneti dhatoho lungilakare ekam rupam tu ksa pratyaya yoge ekam rupam sichi pratyaye am bhave tritiyam rupam sichi pratyaye am abhave amrukshat amrakshit amarchit iti. We will take the next dhatu krusha etadapi sakaranta dhatuhu shalanta dhatuhu iti krutva ksapratyaya bhavati ksapratyaya bhavati chet purvavateva prakriya bhavati a kru sa plus t ityadayah akrukshat iti rupam bhavati akrukshat ksapratyaya yoge sichipakshe atrapi rupadvayam bhavati amagamaha am abhavaha amagame akrachit iti rupam bhavati am ichyasya abhave akarchit iti rupam bhavati prakriya purvavadeva tarhi akrukshat akrachit akarchit iti trini rupani
कृष धातोः लुङि लकारे चिलि प्रत्यये परे नौ वी विल टेक अप द फोर्थ धातु तृप प्रीणने अत्र पूर्वोक्तं पुषादित्वात् अत्र अंगपि भवति च्लेहे अंग भवति अत्र सिच्चि विकल्पेन उक्तः सो एदर सिच् आर अंग विल टेक अप ऑल द ऑल द रूपास तृप प्रीणने अंग पक्षे आ तृप प्लस आ प्लस त वेरी सिंपल अतृपत् इति रूपं भवति सिच्चि पक्षे अत्रापि पुनः अमागमः अम् अभावः अमागमे अत्राप्सीति रूपं भवति प्रक्रिया पूर्ववदेव अम् अभावे अतार्प्सीति रूपं भवति अतृपत् इति अङ् प्रत्यये परे अङ् आदेशे परे सिच् आदेशे परे अम् भावे अत्राप्सीति अम् इत्यस्य अभावे अतार्प्सीति अतृपत् अत्राप्सीत् अतार्प्सीत् इति त्रीणि रूपाणि तृपधातोः लुङि लकारे सिच्वा अत्र अङ्ग्वा द्रुप हर्षमोहनयोः इत्यस्यापि रूपत्रयं भवति अद्रुपत् अद्राप्सीत् अदार्प्सीत् इति एक प्रथमं रूपम् अङ् अ द्रुप् प्लस् अ प्लस् त् अद्रुपत् द्वितीयं रूपं सिचि परे अम्भावे अद्राप्सीत् तृतीयं रूपं सिचि परे सिचि आदेशे परे अम् अभावे अदार्प्सीत् इति नौ विल गो टू द नेक्स्ट सूत्र सेल इगुपधात् अनिटः क्सः लुङि च्लेहे इति अत्र अनुवर्तेते अत्र च्लेहे क्स इति आदेशविधान सूत्रम् कस्मात् भवति क्स इति आदेशः इत्युक्ते शलः शलन्तः धातुः शल् मीन्स् इट् इस् ए प्रत्याहार श्याशासः अन्त्यात् इत्यर्थः इगुपधात् इक् इज अ प्रत्याहार अगेन् इ उ रु लु इक् इग् उपधा यस्य इति अर्थे इगुपधा इगुपध धातुः यत्र उपधा इक् तस्माच्च अनिटः अनिटः इति च्लेः विशेषणम् च्लेः अनिटः वेन् च्लि प्रत्यया is not preceded by it when tli pratyaya unpreceded by it chlehe anitaha natu dhatoh this anititi dhatoh visheshanam nasti kevalam chli ichasya asmin etadrushe dhate etadrushat dhatoh parat padatve ksa pratyayo bhavati chlehe adeshatvena चलन्तः यः धातुः इगुपधः तस्मात् परस्य च्लेहे अनिटः स आदेशो भवति इति सम्पूर्णवृत्तिवाक्यम् नौ विल् टेक् अप् सम् उदाहरणास् पूर्वं सकारान्त एण्ड् षकारान्त वी हव् टेकन् स्पृश एण्ड् कृश सो also we have taken shakarante mrusha also so whatever rupani we have drawn out in the earlier sutra all those rupani will be coming here appearing here shakaranta dhatuna purva vartike udaharanam vartate tasmad teneiva sadrushena spurushya mrusha iti aspruchat amruchat atra kevalam sapratyaya yojanena yad rupam इतः पूर्वम् अस्माभिः साधितं तदेव रूपम् अत्र स्वीक्रियते उदाहरणत्वेन अत्र सप्रत्ययस्य उदाहरणमेव अस्पृच्छत् अमृच्छत् सकारान्तस्य कृष इत्यस्य पूर्वम्
सप्रचय रूपम अकृच्छत् इत्युक्तम् सप्रयोगे स आदेशे सति रूपम् नाउ हकारांत एर्लियर वी हैव नॉट टेकन दिस हकारांत सो वी विल टेक सम एग्जांपल्स विथ हकारांत धातु दुह इति धातु दुह प्रपूरणे इत्यर्थः प्रपूरण मीन्स प्रैक्टिकली इट मीन्स मिल्किंग मिल्किंग दि एनिमल मिल्किंग दि कौ मिल्किंग दि सी बफलो एट्सेट्रा दुह प्रपूरणे दोग्धि इति लट्रूपम् इत्यस्य सविहित रूपम् इदानीं वयं साधयामः कथम् दुह प्लस लुंग अडागमः अ दुह चिलेहे क्स अ दुह क्स प्लस ती इतश्च त अ दुह स त अत्र दुह धातुः दकारादि धातुः दादेर धातोः घः इति सूत्रेण दादेर धातोः झलि परे घ इति आदेशो भवति घ इति आदेशः अन्त्यस्य अक्षरस्य भवति दट मीन्स दुह इत्यत्र दुघ भवति अ दुघ प्लस स प्लस त अगेन हियर अनदर कार्य दिस दुघ इति एकाच धातुः अत्र बशः भस्भावः एकाचो बशो भष् झेलिपरे इति सूत्रेण अत्र बशः बश मीन्स जबगड़ जबगड़ दश अत्र बश स्वीक्रियते अत्र दकारः दकारः बश तस्य भस्भावो भवति दट मीन्स दकारस्य धकारादेशो भवति देन दि रूपा विल बी ट्रांसफॉर्म्ड इनटू अ धु प्लस घ प्लस सा प्लस त अत्र धु घ इदानीं खरिचा इति अत्र घकारस्य चर्त्वं भवति ककारः आ धु क घकारस्य ककारः आ धु क आफ्टर दट सा एंड त आ धु क सा त आफ्टर ककार सकार गेट्स सकार इनको हो आदेश प्रत्ययो हो इति पूर्वक सूत्रेण आ धु क सा प्लस त अधुच्छत इति रूपं भवति अधुच्छत अधुच्छत मीन्स मिल्क्ड मिल्क्ड इन द पास्ट एवमेव अन्यत धातुः अन्यः धातुः लिह हकारांतः लिह आस्वादने टू लिक आस्वादन मीन्स टू लिक टू टेस्ट टू सिप तस्मात् च्लेहे स आदेशो भवति एतेन सूत्रेण नाउ विल टेक अप द प्रक्रिया सेम थिंग एज बिफोर अडागमः धातुः लिह प्रत्ययः क्स इतश्च इति त अलिह स त अत्र हकारस्य हो ढः इति कार्यम् हकारस्य ढकारो भवति अ लिड् स त अत्र ढकारात् परं सकारः वर्तते षडोः कः सि इति सन्धिसूत्रेण ढकारस्य ककारो भवति अलिक् प्लस स प्लस त आदेशप्रत्यययोः इति सूत्रेण सकारस्य षकारो भवति अलिक् षत् देन् इट् बिकम्स् अलिच्छत् इति अन्तिमं रूपम् अलिच्छत् मीन्स् हि लिक्ड् आर् हि सिप्ड् हि टेस्टेड् इट् नौ इन् दि सूत्र शल शलन्तानां धातूनामेव इत्युक्तम् वाट् अबौट् दि अशलन्ताः धातवः विल् टेक् अप् सम् एक्साम्पल्स् आफ् अशलन्ताः
where the last letter of the dhatu is not shall. Bhidir vidarane iti dhatu. Bhidir vidarane. Bhidir means ir is it here. So bhid shishyate dakaraha. Ante dakaraha vartate tad na shall. Shall. Tasmat luni chlehe ksa nabhavati. Ksa nabhavati chet sicheva bhavati. Now we'll take up sichi. A bhid s plus t. Sichi vruddhi parasmai padesu iti ikarasya aikaro bhavati vruddhihi. Asti sicho aprukte iti purvokta sutrena idagamaha bhavati. Abhayid plus sit. Sakaraha sa plus iagamaha plus t. Sit bhavati. Abhayid. Abhayid sit. Karicha iti sutrena atra dakarasya sakare pare dakarasya chartum bhavati. Abhayit sit. Abhayit sit. Abhayit sit means vidaranam kritam vidaritavan ichartha. Chidir takaranta dhatuhu atrapi ir ittu bhavati. Chidir dvaidhi karane. Dvaidhi karana means cutting into two pieces. Same prakriya abhayit sit iti. Tadeva prakriya atrapi achchayit sit iti rupam bhavati. Achchayit sit means he has made it into two. He has tore down the two pieces. He tore down the original thing into two pieces. Again, igupadhat ityuktam. Shalantanam dhatunam igupadhadeva saha prachayo bhavati. Yadi ik upadha nabhavati tarhi ksaprachaya nabhavati purvam utsargaha eva sichi agachati. We will take one example. Shalantaha kintu ig upadha nasti. Daha bhasmi karane. Hakarantaha. Bhasmi karana means burning it down. Daha. Hakarantaha. Shalantaha. Kintu upadha akaraha atra. Dakarat param akaraha. Ig upadha nasti. Tasmat ksa na bhavati sicheva bhavati. Chilehi sicheva bhavati. Now, as before, adagamaha, dah, sichi plus ti. Sichi sakaraha, itascha iti t. Atrapi hakarasya dhatvam. A dadh plus s plus t. Atrapi षडोः कः सि इति धकारस्य सकारे परे ककारो भवति. अ दक् अत्र भस्भावोऽपि भवति. दकारस्य धकारः एकाचो भशो भस् इति. अ धक् स प्लस् ईत् सिचि वृद्धि परस्मैपदेषु इति सूत्रेण सिचि परे धक् इत्यस्य अकारस्य दीर्घः भवति. आदेश प्रत्ययोः इति सकारस्य सकारो भवति. तर्हि अधाक् प्लस् ष अधाक् प्लस् ष प्लस् ईत् ककार सकारः छकारः उच्यते. अधाक्षीत् इति रूपं भवति. अधाक्षीत् मीन्स् हि हेड् बरण्ट् इट् डौन्. वि हव् टेकन् वन् एक्साम्पल् एस् फार् एस् इस् Igupadha nasti atra. Chalantam asti, igupadha nasti. We have taken one udaharanam. Anitaha ityuktam. Anitaha chlehe eva saha bhavati iti. Why it is told? Yatra chlipurvam idagamaha bhavati tatra eva. Yatra chlipurvam idagamaha anitaha ityuktam. Yatra idagamaha na bhavati tatra eva ksa bhavati. Yatra chlipurvam idagamaha bhavati
सा न भवति सिचेव भवति. यू विल टेक अप कृष धातु. कुश नॉट कृष कुश सकारांतः शलंतः अत्र उपधा अपि उकारः. कुश मीन्स कुश निष्कर्षे एक्सट्रैक्टिंग पुलिंग ऑफ ascertaining the certainty of the karyam. All these meanings are there. So here chleh sichu bhavati. Kimardam atra chli it sahitam bhavati. So we have to take idagamaha before sakara sichi. Adagamaha kush dhatuhu idagama sahita sichi is ta. ईडागम अकुश प्लस इस प्लस ईत अत्र कुशधातो हो गुणः कोश भवति. किमर्थम इस्सिति सिच प्रत्ययः सार्वधातुक अर्धधातुको इति गुण उपधा गुणः भवति. अकोश भवति. अकोश प्लस ई स ईत इटै ईटि इति पूर्वत सूत्रेण इटः परस्य सिचः ईकारे परे लोपः भवति. तर्हि सकारः लुप्यते. अकोश प्लस ई ईत मध्ये सकारस्य लोपः. ई प्लस ई सवर्णदीर्घः अकोशीत इति रूपं भवति. कुशधातोः अकोशीत इति रूपं. एतद् च्लेः सिचि इडागम सहित च्लि. अनदर एग्जांपल इज मुसस्तेये स्टीलिंग चोरणम. मुसस्तेये कुशधातुरेव तादृशमेव अत्रापि. अमोशीत he stole. Now we will go to the next sutra. Slisha alingane atra dhatoho lungi chlehe saha iti sarvam anuvartate. Chlehe sapratyayanta rupam etad slisha dhatoho alinganardhe eva. आलिंगन मीन्स एम्ब्रेसिंग उपगूहनम परिस्वंग. स्लिष आलिंगने इति धातोः आलिंगन क्रियावचनात् इत्यर्थः. परस्य च्लेहे स आदेशो भवति. पूर्वसूत्रेण स्लिष इति अपि शलंत धातुः. अत्र शलंत युगुपधः. शलंतः युगुपधश्च तेनैव अत्र क्षा इति सिद्धः. पूर्वसूत्रेणैव क्षा सिद्धः. किन्तु आलिङ्गने इति नियमस्य कृते एतद् पुनः स्वीकृतम्. नियमार्थम् अत्र पुनः वचनं स्वीकृतम्. आलिङ्गनार्थे एव न तु अन्यत्र अर्थेषु. श्रीषधातोः अन्यत्र अर्थे एतद् कार्यं न भवति इति वक्तुम् अत्र पुनः पृथक्त्वेन अत्र सूत्रं कृतम्. Now we will take the example slisha dhatu. Only one dhatu is there. Aslichat iti rupam. Aslichat kanyam devadattaha iti vakyam udaharanam. What does it mean? Devadattaha, the person called devadatta, aslichat kanyam. Aslichat means alinganam krutavan. He has embraced that kanya. Kanya means unmarried girl. It can be he wants to marry her or she may be his own daughter. Now the prakriya will think of. Slisha dhatuhu alinganarthe. Sadharanataya tad ang purvakam bhavati. Ang upasarge purve slisha dhatuhu. Tasmat vayam udaharanatum svikurmaha. Slisha dhatuhu. Adagamaha. स्लिष अनंतरम क्सा अनंतरम ती इतश्च इति त
पुनः षकारस्य ढकारः किमर्थम षडोः कः सी अत्र क्सा इत्यस्य सकारः एव वर्तते सो षकारस्य सकारे परे षकारस्य ढत्वं भवति तेन अ श्री क असली ढ प्लस स प्लस ता भवति ढकारस्य काकारः असली क प्लस सा प्लस त अत्र ककारात् परं सकारस्य सकारः ककार सकारौ क्षा भवति असली क्षत इति रूपं भवति आंग पूर्वं कृतं चेत् असली क्षत आश्लिक्षत मीन्स आलिंगनम कृतवान इत्यर्थः आश्लिक्षत कन्याम देवदत्तः इति वाक्य रूपेण उदाहरणं दत्तम् नौ आलिंगने इत्युक्तं किल अत्र दट मीन्स आलिंगन इति तस्मात् भिन्नः यदि अर्थः भवति तत्र न भवति एषः प्रत्ययः इति तर्हि तत्र न भवति चेत् सा पुषादि द्युतादि लुदितः इति सूत्रेण अत्र चिलेः अङ् उच्यते अनन्तरसूत्रे उच्यते सो हियर् अनालिङ्गनार्थे वेन् आलिङ्गनम् इस् दि नाट् मीनिङ्ग् हियर् चिलेः अङ् इति प्रत्यय आदेशो भवति तत्र एकं वाक्यम् उदाहरणत्वेन वदामः समाश्लिषत् जतु काष्ठम् जतु मीन्स् लैक्स् काष्ठम् मीन्स् वुडेन् लाग् हियर् श्लिषधातोः आलिङ्गनभिन्नार्थः वन् आफ् दि मीनिङ्ग्स् ईस् टु बरन् श्लिषदाहे इफ् यु टेक् दि मीनिङ्ग् बरन् समाश्लिषत् इति रूपं लुङ् रूपं हि हेड् बरण्ट् इत्यर्थे हि हेड् बरण्ट् दि लेक्स् लाग् टु एक्स्ट्राक्ट् लेक्स् फ्रम् इट् अत्र तस्य प्रक्रियां पश्यामः सम् आङ् इति उपसर्गद्वयं तत्पूर्वक श्लिष दाहे अडागमः श्लिष् अत्र अङ् इति प्रत्ययः श्लेः अङ् भवति अश्लिष् अङ् मीन्स् अकारः अश्लिष् प्लस् आ प्लस् त् धत्वं न भवति अत्र किमर्थम् अनन्तरं सकारः नास्ति अकारः वर्तते सम् प्लस् आ प्लस् अश्लिषत् अङ्गविधानं बहु सुलभं भवति अश्लिष् अङ् प्लस् त् इति स्थिते अश्लिष् आ प्लस् त् अश्लिषत् सम् आङ् पूर्वकं समाश्लिषत् हियर् इफ् यु टेक् श्लिष दाहे इति मीनिङ्ग् देन् इट् बिकम् इट् मीन्स् हि हेड् बरण्ट् इट् अनदर् मीनिङ्ग् आल्सो केन् बि टेकन् श्लिष मीन्स् स्टिकिङ्ग् आन् एड्हेरिङ्ग् टु आलिङ्गनभिन्नः एव तत्रापि समाश्लिषत् इति रूपं भवति समाश्लिषत् जतु काष्ठम् इत्युक्ते दि वेक्स् एड् हेड् एरड् टु दि वुडेन् लाग् द नेक्स्ट् सूत्रं न दृशः अत्र निषेधसूत्रं च्लेः सप्रत्ययविधानं कृतं पूर्वं तद् न भवति इत्युक्तम् अत्र न दृश्यः दृश्यः इति धातुः दृशिर्प्रेक्षणे इति धातोः परस्य च्लेः स आदेशः न भवति यत् प्राप्तं पूर्वसूत्रेण तद् निषिद्धमत्र दृशिर्प्रेक्षणे अत्र शकारान्तः शलन्तः अत्र दृ इति ऋकारः उपधा इगुपधस्य पूर्वं शल् इगुपधात् अनिटः शलः इगुपधात् अनिटः क्सः इति क्सप्राप्तः पूर्वेण सूत्रः प्राप्तः क्सः
अनेन प्रकृत सूत्रेण निषिध्यते लुसेर धातोः परस्य च्लेहे सादेशो न भवति प्रतिषिद्धे अस्मिन् किं भवति वक्ष्यमाण सूत्रेण दृशिरिति इर्रिति तत्र इत् वर्तते इरितो वा इति सूत्रेण विकल्पेन अंग भवति यदि अंग न भवति सिच् भवति इरितो वा इत्युक्तं किल अंग न भवति चेत् सिच् भवति तर्हि दृशिर् धातोः अंग वा सिच् वा भवतः विल टेक अप बोथ दि रूपास दृश्य अडागमः दृश्य अंग प्लस त अदृश्य प्लस आ प्लस त अनन्तरं अंग विहिते नित्वात् गुण निषेधः किन्तु रुदृशोः अंगि गुणः इति अनन्तर गुणविधान सूत्रेण पुनः गुणः प्राप्तः रपरत्वेन दृश्य दर्शि भवति आ दृश्य प्लस आ त इति स्थिते दृश्य चस्य दर्शि भवति अदर्श्यत् इति रूपम् अदर्श्यत् मीन्स् सा इत्यर्थः पक्षान्तरे सिच् भवति अडागमः दृश्य प्लस स प्लस त सृजि दृश्योः झलि अम् अकिति सूत्रेण अमागमो भवति वद व्रज हलन्तस्य अचः इति वृद्धिर्भवति चकारस्य षत्वं कत्वं पूर्वसूत्र पूर्व उक्त सूत्रेण अदृश्य प्लस अडागमः अद्रु प्लस आ प्लस श प्लस स प्लस त सकारस्य सकारः अनन्तरं सकारस्य ककारः अनन्तर सकारस्य सकारः सर्वं भवति अस्ति शिचो अपृक्तस्य इति इडागमः भवति अद्राक्षीत् इति रूपं भवति अद्राक्षीत् आल्सो मीन्स् सीन् इत्यर्थः पास्ट् टेन्स् अदर्श्यत् अद्राक्षीत् अर्थः समानः एव किन्तु रूपं भिन्नं किमर्थं चेत् अत्र प्रत्ययस्य भिन्नत्वेन With this, we will come to our end with Shanti Mantra. Om Sahanavavatu Sahanau Bhunaktu Sahaviryam Karavavahai Tejasvinavadhitamastu Mavidvishavahai Om Shanti Shanti Shanti